ओम अस्मद्गुरुभ्यो नमः। ओम प्रह्लाद वरदाय नमः। ए फाइन मॉर्निंग फोर महापुरुषास मीट एट ए प्लेस। द फोर आर सनका, सनंदना, सनातना, सनत्कुमारा। They met and thinking among them that we have our own individual devotional qualities. If possible, we combine all our bhakti qualities and quantities together. After their thinking, fortunately, the thought came into realization. The combination of qualities of the four Mahabhaktas form is Prahlada. That is the greatness of our Prahlada. We chant two slokams related to Prahlada and Narasimha from Sri Narayana Ashtakam. This Ashtakam may call as Arthatrana Parayana Ashtakam. This Ashtakam is preferable to chant while go to bed every day. We chant first and second slokams among eight slokams. Let us start the slokams. वात्सल्याद अभय प्रदान समयादार्तार्ति निर्वापणात् औदार्यादघशोषणादगणित श्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगता मेते भवन् साक्षिणः प्रह्लादश्च विभीषणश्च करिराट् पांचाल्यहल्याध्रुवः। वात्सल्यादभयप्रदानसमयादार्तार्तिनिर्वापणात् औदार्यादघशोषणादगणितश्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगता मेते भवन् साक्षिणः प्रह्लादश्च विभीषणश्च करिराट् पांचाल्यहल्याध्रुवः। प्रह्लादास्ति यदीश्वरो वद हरिः सर्वत्र मे दर्शय स्तंभे चैवमिति ब्रुवन्तमसुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखैः वात्सल्यमापादायन् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। प्रह्लादास्ति यदीश्वरो वदहरिः सर्वत्र मे दर्शय स्तंभे चैवमिति ब्रुवन्तमसुरं तत्राविरासीद्धरिः वक्षस्थस्य विदारयन्निजनखैः वात्सल्यमापादायन् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। मङ्गलाशासनम्। हिरण्यस्तम्भसम्भूतिप्रख्यातपरमात्मने प्रह्लादार्तिमुषे ज्वाला नारसिंहाय मंगलम्।
मंगलाशासनपरैः मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मंगलम्। ओम तत्सत्। सर्वं श्रीकृष्णार्पणमस्तु। ओम अस्मद्गुरुभ्यो नमः।